अपि निर्वाचन दिने षड्विंशे दिनाङ्के निर्वाचन सन्दर्भे अवश्यं कमलपुष्पं स्मरन्तु राजीव चन्द्रशेखरं विजयश्री लालितं कुर्वन्तु प्रधानमन्त्रिणः नरेन्द्रमोदी वर्यस्य वाग्दानं तिरुवनन्तपुरस्य वाग्दानं राजीव चन्द्रशेखरः अस्मत् सौभाग्यं राजीव चन्द्रशेखरः अयो करमन ग्रामवासिनः वयं सर्वेपि अस्माकं मतं सार्थकं कुर्मः गत 15 वर्षाणि व्यर्थानि जातानि 15 वर्षाणि व्यर्थानि जातानि वयमितः परम् एकैकं क्षणमपि सार्थकं कुर्मः राजीव चन्द्रशेखरस्य विजयेन प्रधानमन्त्री आवास योजनां सार्थकं कुर्मः प्रधानमन्त्री उज्ज्वला योजनां सफलं कुर्मः प्रधानमन्त्री आयुष्मान आरोग्य पद्धतिं सार्थकं कुर्मः प्रधानमन्त्री कौशल विकास योजनां सफलं कुर्मः प्रधानमन्त्रिणः विजयः राजीव चन्द्रशेखरस्य विजयः तिरुवनन्तपुरस्य विजयः करमन ग्रामस्य विजयः अयो करमन ग्रामवासिनः भवतां सर्वेषां दर्शनाय अस्मत् स्थानार्थी भारतीय जनता दलस्य स्थानार्थी देशीय गणतंत्र दलस्य स्थानार्थी राजीव चन्द्रशेखरः इदमिदानीम् अत्र SMRV महाविद्यालयस्य समीपम् आगच्छति करमन ग्रामस्य संपूर्ण मतदातॄणां दर्शनाय इदमिदानीं चन्द्रशेखरः राजीव चन्द्रशेखरः अत्र समागच्छति वयं सर्वे अपि अस्मत् सौभाग्येन तं स्थानार्थिनं प्राप्तवन्तः अतः राजीव चन्द्रशेखरः तिरुवनन्तपुरं लोकसभा मण्डलस्य प्रतिनिधिः भवेत् राजीव चन्द्रशेखरः तिरुवनन्तपुरं लोकसभा मण्डलस्य प्रतिनिधिः न राजीव चन्द्रशेखरः केन्द्रमन्त्रिसभायाः प्रधान मन्त्री भवेत् उत्तमं मन्त्रिपदम् अलङ्कुर्यात् एवं तिरुवनन्तपुरस्य सौभाग्यं राजीव चन्द्रशेखरः तं विजयश्री लालितं कुर्मः इदानीं राजीव चन्द्रशेखरः अत्र समागच्छति अस्माकं सर्वेषां दर्शनाय अयो करमन ग्रामवासिनः भवन्तः सर्वे अपि SMRV विद्यालय समीपम् आगच्छन्तु राजीव चन्द्रशेखरस्य उत्साहं यच्छन्तु इति प्रार्थयामः।